श्रीगुरुभ्यो नमः। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। धन्यवादः महोदय। अस्तु, गतसप्ताहे वयं किं पठितवन्तः? जुहोत्यादिगण किञ्चित् जुहोत्यादिगण, तदनन्तरं सन्नन्त विषये किमपि किञ्चित् पठितवन्तः इति मन्ये। तदनन्तरं तावदेव। द्विकर्मकधातुः। द्विकर्मकधातुः। अस्तु, किमपि संशयः अस्ति वा? मम संशयः अस्ति, कुहश्चु why ha is becoming jha? हकारः वा? हकारः hakara. Why hakara is becoming jha? तत्र उच्चारणस्थानम् इति अस्ति। बाह्यप्रयत्नः, अन्तःप्रयत्नः, एतादृशं बहवः विषयाः सन्ति। तत्र हकारस्य उच्चारणस्थानं, तस्य बाह्यप्रयत्नम्, अन्तःप्रयत्नं, तेषां सर्वाणि स्थानानि, तानि सर्वाणि स्थानानि यथा चतुर्थवर्णे भवति तादृशं हकारे अपि भवति। अतः हकारस्य द इक्वलेंट लेटर ऑफ हकार वदामः चेत् चतुर्थवर्णः सर्वेषु वर्गेषु भवति। सर्वेषु वर्गेषु चतुर्थः वर्णः। क वर्गे घकारः, च वर्गे झकारः। किन्तु अत्र तादृशं सर्वेषु वर्गेषु चतुर्थः वर्णः एव हकारस्य समानं भवति। उच्चारणस्थानं वा, अन्तःप्रयत्नं, बाह्यप्रयत्नं वा किमपि। किन्तु अत्र सूत्रे किम् अस्ति? केवलं कुहोश्चुः इति अस्ति। चकारः एव तत्र आदेशः भवति। अतः चकारस्य चतुर्थः वर्णः जकारः, हकारस्य स्थाने आदेशः भवति। कुहोश्चुः इत्युक्ते कावर्गस्य स्थाने अपि चावर्गीयवर्णाः एव आदेशः भवति। तादृशं हकारः इत्युक्ते तत्रापि चावर्गीयवर्णः अपि किमपि तत्र आदेशः भवति। तत्र चतुर्थवर्णः एव तत्र आदेशः भवति। किमर्थं चेत् तत्र समानं भवति। उच्चारणस्थानं, बाह्यप्रयत्नम्, अन्तःप्रयत्नं। तत्र एक मुद्रणम् अस्ति, सौम्या कृष्णपूर् याः मुद्रणम् अस्ति, अहम् अनन्तरं शेर् करोमि। तत्र सा वदति प्रयत्नस्थानस्य विषये, उच्चारणस्थानस्य विषये। तद् अनन्तरं पश्यन्तु सर्वे, अहं शेर् करोमि। सम्यक् अवगच्छति? किमपि संशयः अस्ति वा? भगिनी, अभ्यासः अभ्यस्तवर्णः एतस्मिन् विषये किञ्चित् पुनः पुनरावर्तनं शक्यते वा? पुनरावर्तनं वा? एकवारं किञ्चित्। अस्तु, एकनिमिषम्, अहं स्लैड् शेर् करोमि। एकनिमिषम्। केवलं धातु तत्र द्वित्वं भवति किल, धातोः द्वित्वं भवति किल। अभ्यासः किम्, अभ्यस्तं किं, तदेव प्रश्नः किल। अस्तु, अत्र कादिति धातुः, तस्य द्वित्वं भवति। तत्र भागद्वयम् अस्ति। प्रथमः भागः अभ्यासः, तत्र एव सर्वाणि कार्याणि भवन्ति। अतः एव अभ्यासकार्याणि इति नाम। अस्तु, उभौ अभ्यस्तम्, उभौ अभ्यस्तम्।
द्वयमपि मिलित्वा अभ्यस्तम् इति उच्यते। अस्तु। प्रथमः भागः केवलं प्रथमः भागः अभ्यासः, द्वयमपि मिलित्वा अभ्यस्तम्। तत्र द्वितीयभागे गुणकार्यं भवति तत्र जुहोत्यादिगणे। धन्यवादः। किमपि संशयः अस्ति वा? अस्तु, प्रारम्भं कुर्मः। गतसप्ताहे एकः प्रश्नः आसीत् धातुविषये, अतः आदौ अहं तस्मिन् विषये वदामि। तत्र क्षिप् इति धातुः तुदादिगणे अपि भवति, दिवादिगणे अपि भवति। तत्र रूपे एव भेदः अस्ति, अर्थे समानमेव, अर्थे किमपि भेदः नास्ति। तुदादिगणस्य धातुः क्षिप् अपि टु थ्रो इत्येव अर्थः। अत्र दिवादिगणस्य धातुः क्षिप् अपि टु थ्रो इत्येव अर्थः, समान अर्थः एव भवति गणद्वये अपि, किन्तु तत्र रूपे भेदः अस्ति। अत्र विकरणप्रत्ययः भिन्नः विकरणप्रत्ययः। तुदादिगणस्य विकरणप्रत्ययः अकारः, अतः क्षिपति, पकारः अकारः योजयित्वा क्षिपति इति भवति। दिवादिगणस्य विकरणप्रत्ययः यकारः, अतः क्षिप् योगः य योगः ति, क्षिप्यति। अतः वानरः आम्रफलानि क्षिपति, वानरः आम्रफलानि क्षिप्यति, द्वयमपि वक्तुं शक्नुमः। वक्तुः विवक्षा, यथा भवान् भवती वक्तुम् इच्छति तादृशं वक्तुं शक्नुमः, वयं वक्तुं शक्नुमः। अतः वानरः क्षिपति इति धातुः गणे द्वये अपि दृश्यते एव, किन्तु तत्र अर्थे समानं, रूपे एव भेदः अस्ति। अतः द्वयमपि साधुरूपमेव, क्षिपति अपि साधुरूपमेव, क्षिप्यति अपि साधुरूपमेव, किन्तु वयं प्रयोगे केवलं क्षिपति इत्येव अधिकतया प्रयोगे वयं अस्ति इति कारणेन प्रयोगं कुर्मः। अतः क्षिपति अपि साधुरूपं, क्षिप्यति अपि साधुरूपं, द्वयस्य धातुः अपि क्षिप्येव। स्मी धातुः अपि तादृशमेव, अत्र भ्वादिगणे अपि अस्ति, चुरादिगणे अपि अस्ति, किन्तु रूपे एव भेदः। अत्र भ्वादिगणे स्मयते, विकरणप्रत्ययस्य कार्येण एव तत्र भेदः भवति रूपेषु। अतः भ्वादिगणे स्मयते, तत्र चुरादिगणे स्माययते, किन्तु तत्र अर्थे भेदः नास्ति, टु स्मैल् इत्येव अर्थः। अतः शिशुः स्मयते, स्माययते, द्वयमपि वयं वक्तुं शक्नुमः। तादृशमेव कृशपि, कर्षति इति भ्वादिगणे रूपं भवति, तुदादिगणे कृशति इति भवति, किन्तु अर्थे भेदः नास्ति, रूपं समान, रूपे एव भेदः, अर्थे किमपि भेदः नास्ति। अतः कृषकः कर्षति इति अपि वक्तुं शक्नुमः, कृषकः कृशति इति अपि वक्तुं शक्नुमः। किदपि तादृशं, किद्यते इत्युक्ते टु बि सैड् इति अर्थः। दिवादिगणे तस्य रूपं किद्यते, रुदादिगणे किन्ते, वृद्धा शिरोवेदनया किद्यते, नो चेत् किन्ते इति अपि वक्तुं शक्नुमः। किन्तु सामान्यतया प्रयोगे किम् अस्ति इत्युक्ते क्षिपति इत्येव अस्ति, तत्र स्मयते, तदनन्तरं तत्र कृशति, केचन जनाः कृशति इति वदन्ति, केचन जनाः कर्षति इति वदन्ति। तदनन्तरं किद्यते, किन्ते इति अस्ति, किन्तु वयं प्रयोगे किद्यते इति एव प्रयोगं कुर्मः किल, अतः प्रसिद्धः इत्युक्ते किद्यते एव तत्र। किन्तु केचन धातवः सन्ति, तत्र रूपे अपि भेदः अस्ति, अर्थे अपि भेदः अस्ति। वृत् इति धातुः वर्तते इत्युक्ते टु बि, टु एक्सिस्ट् इति अर्थः। वादिगणे तस्य अर्थः अस्ति इति तस्य अर्थः, किन्तु दिवादिगणे वृत्यते इति अस्ति। अतः तत्र रूपे अपि भेदः अस्ति, अर्थे अपि भेदः अस्ति।
अत्र विद्यते इत्युक्ते चिनोति इति अर्थः। दिवादिगणे चिनोति इति अर्थः। युज् अपि तादृशमेव। युज्यते इति दिवादिगणे भवति, तस्य अर्थः टु फोकस्। रुदादिगणे युनक्ति, तस्य अर्थः भिन्नः, टु जायिन्, बन्धनम् इति अर्थः भवति। न्याधातुः अपि तादृशमेव, जानाति इति क्रयादिगणे, किन्तु चुरादिगणे ज्ञापयति इति अस्ति। रूपे अपि भेदः अस्ति, अर्थे अपि भेदः अस्ति। अतः धातुः, केचन धातुः रूपे अपि भेदः भवति, अर्थे अपि भेदः भवति। केचन धातवः तत्र रूपे भेदः भवति किन्तु अर्थे भेदः न भवति। तादृशं वयं गणं दृष्ट्वा वयम् अवगन्तुं शक्नुमः तत्र किमपि अन्यः अर्थः अपि अस्ति वा धातोः, नो चेत् अर्थः समानमेव किन्तु केवलं रूपे एव भेदः अस्ति वा इति वयं सर्वं धातुपाठे दृष्ट्वा ज्ञातुं शक्नुमः। किमपि संशयः अस्ति वा? भगिनी, क्षिप् धातोः क्षेपयति इत्यपि रूपम् अस्ति खलु चुरादिगणे? तद् निजन्तरूपम्। निजन्तम्। किमपि संशयः अस्ति चेत् पृच्छन्तु, नो चेत् अग्रे सरेम। भगिनी, तुदादि दिवादि व्यादि चुरादि एतेषां सब गणं नामं भवति। Means there are 10 ganas na, gana 1 to gana 10. सत्यं। So these are the names of दशगणाः सन्ति। दशगणाः सन्ति, किन्तु एते धातवः केवलं तत्र तुदादिगणे, क्षिप् इति धातुः केवलं तुदादिगणे अस्ति, दिवादिगणे अस्ति। एकः अपि गणः अस्ति इति चिन्तयामि, किन्तु अहं केवलं तुदादि दिवादि स्वीकृतवती। तादृशं स्मे इति धातुः केवलं भ्वादिगणे अस्ति, चुरादिगणे अस्ति। धन्यवादः। अस्तु, गतसप्ताहे वयं किञ्चित् सन्नन्तस्य विषये दृष्टवन्तः। अद्यापि वयं पश्यामः। सन्नन्ते नूतन धातोः निर्माणं भवति। ते धातवः धातुपाठे नास्ति। ते धातवः निर्मिताः नूतन धातुः, अतः ते धातवः नूतन धातवः इति कारणेन धातुपाठे न भवति। ते आतिदेशिक धातवः इति उच्यन्ते। ये धातवः धातुपाठे सन्ति ते औपदेशिक धातवः। तत्र पाणिनिमुनिना उपदेशं कृतम् इति कारणेन एव औपदेशिक धातवः। ते धातवः पाणिनिमुनिः उपदेशं कृतवान्, अतः एव तेषां नाम औपदेशिक धातवः। तत्र ते एव धातुपाठे दृश्यन्ते। सो पिपटिष इति नूतन धातुः, पट् इति धातुः एव धातुपाठे अस्ति। पिपटिष इति नूतन धातुः धातुपाठे नास्ति, आतिदेशिक धातुः, किन्तु तस्य लट्लकाररूपं यथा भ्वादिगणे भवति तादृशमेव तत्रापि भवति। यथा भ्वादिगणे पट् इति धातुः अस्ति चेत् पठति, पठतः, पठन्ति, पठसि, पठतः, पठत, पठामि, पठावः, पठामः इति भवति। तादृशमेव पिपटिष अपि। पिपटिषति, पिपटिषतः, पिपटिषन्ति, पिपटिषसि, पिपटिषतः, पिपटिषथ, पिपटिषामि, पिपटिषावः, पिपटिषामः इति। तत्र पिपटिषति इत्युक्ते पठितुम् इच्छति इति अर्थः। पट् इत्युक्ते पठति, पठनं करोति इति अर्थः। पिपटिषति इत्युक्ते पठितुम् इच्छति इति अर्थः।
एतादृशं रूपाणि एव लोट् लङ् विधिलिङ् अपि भवति। इत्युक्ते तत्रापि लोट् लकारे पिपठिषति ति स्थाने तु भवति, पिपठिषतु इति। केवलम् अहं प्रथमपुरुष एकवचनं वदामि। लङ् अपि तत्र अपिपठिषत् इति भवति, विधिलिङ् पिपठिषेत् इति भवति। अस्तु, आदौ वयं लट् लकार रूपाणि किम् इति जानीमः। अभ्यासं कृत्वा एव भवति, अतः किञ्चित् अभ्यासं कुर्मः। आदौ रूपं किम् इति किञ्चित् जानीमः। अत्र मुमुक्ष इति धातुः नूतनधातुः, सन्नन्तधातुः। ये सर्वे अपि सन्नन्तधातुः एव। नीलवर्णे यद्यपि अस्ति ते सर्वे अपि सन्नन्तधातुः। मुमुक्ष इति सन्नन्तधातुः, तस्य प्रथमपुरुष एकवचनं मुमुक्षति इत्युक्ते मोक्तुम् इच्छति इति अर्थः। कोऽपि पठति वा? केवलं पठतु, दृष्ट्वा पठतु, तावदेव। मुमुक्षु मुमुक्षति मोक्तुम् इच्छति। चिकादिश चिकादिशति खादितुम् इच्छति। जिगमिष जिगमिषति गन्तुम् इच्छति। विवक्ष विवक्षति वक्तुम् इच्छति। लिलिखिष लिलिखिषति लेखितुम् इच्छति। रिरक्षिष रिरक्षिषति रक्षितुम् इच्छति। चिकीर्ष चिकीर्षति कर्तुम् इच्छति। तितीर्ष तितीर्षति तरितुम् इच्छति। दित्स दित्सति दातुम् इच्छति। ईप्स ईप्सति आप्तुम् इच्छति। सुषुप्स सुषुप्सति स्वपितुम् इच्छति। धन्यवादः महोदय। अत्र केचन धातुषु वयम् ऊहं कर्तुं शक्नुमः। वस्तुतः धातुपाठे कः धातुः एतदिति। अत्र मुमुक्षति मुच् इति धातुः, धातुपाठे मुच् इति धातुः। चिकादिश तत्र काद् इति मध्ये तत्र प्रथमवर्णं त्यजतु, प्रथम अक्षरं त्यजतु। ओके, तदनन्तरं किम् अस्ति इति पश्यन्तु। तत्र काद् इति कादिशति, काद्, अतः काद् इति एव तस्य धातुः। जिगमिषति तत्र गमि इति अस्ति, अतः गम्। विवक्षति तत्र वच् वच् इति धातुः। लिलिखिषति किं भवति धातुः? लिक् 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 धातुः। रिरक्षिषति तत्र रक्ष। चिकीर्षति किञ्चित् भिन्नः, सर्वदा कृ धातुः भिन्नकार्यमेव भवति तत्र। चिकीर्षति कृ धातुः, कृ। तितीर्षति तादृशं यथा कृ तादृशं तृ। कीर्षति तीर्षति कृ धातुः, तत्र तृ धातुः। दित्सति अपि दा धातुः अपि कृ धातुः इव एव, किञ्चित् भिन्नरूपमेव सर्वदा भवति। दा धातुः, दित्सति दा धातुः। ईप्सति आप् आप् धातुः। प्राप्नोति प्राप्स्यति तादृशं। प्राप्तुम् इच्छति। ईप्सति प्राप् धातुः। सुषुप्सति स्वप् स्वप् धातुः। महोदय, तस्य आप् धातुः तनादिगणे अस्ति किल? तनादिगण आप्नोति, नो स्वादिगणे। आप्नोति किल? आप्नोति स्वादिगणे, स्वादिगणे। स्वादिगणे कथम् ईप्सति इति भवति? न स्मरामि अद्य। तत्र इदानीं मा चिन्तयतु, किमपि न। तत्र अन्यत् सूत्रं भवति, अतः तत्र भिन्नरूपं भवति।
वयं अस्तु आम् अभ्यासकार्याणि कुर्मः किन्तु तत्रापि आप् इति विषये मास्तु किमर्थं चेत् तत्र किञ्चित् अन्यत् सोपानमपि अस्ति अन्यत् सूत्रमपि भवति सामान्य अभ्यासकार्याणि किम् इति वयं पश्यामः ओके अस्तु न पठितवन्तः किल न पठितवन्तः न पठितवन्तः तत्र रूपं किञ्चित् भिन्नः भवति इति कारणेन वयं केवलं सामान्य अभ्यासकार्याणि एव कृतवन्तः तदपि जुहोत्यादिगणस्य धातवः एव वयं धातूनेव वयं दृष्टवन्तः अत्र सन्नन्ते सर्वेषु धातुषु अभ्यासकार्याणि भवन्ति किन्तु जुहोत्यादिगणे केवलं जुहोत्यादिगणस्य धातुषु एव भवति केवलं 26 धातवः एव जुहोत्यादिगणे सन्ति तेषु एव अभ्यासकार्याणि भवन्ति जुहोत्यादिगणे किन्तु सन्नन्ते सर्वेषु धातुषु अभ्यासकार्याणि भवन्ति वयं पश्यामः किन्तु आप् धातुः परन्तु ईप्सति इत्येव तस्य रूपम् इति अस्तु अहं चिन्तयामि ऐ फॉरगॉट ओके ओ न अस्तु अत्र बहु वदतु अत्र मुमुक्ष चिकादिश जिगमिष एतत् सर्वं धातु एव खलु आम् सन्नन्तधातुः सन्नन्त किन्तु अत्र the vyanjanakshara is sampurna with there is a swara also there but in other dhatus like for example khad tatra halantyam asti it's not independent there only vyanjana is there but here vyanjanakshara with swara it is seen there why is that so kutra all the dhatus whatever is been mentioned mumuksh iti bhavet अत्र सम्पूर्णम् अस्ति मुमुक्ष अकार श्रूयते अकारं श्रूयते why is that is my question why not mumuksh why not चिकादिश न तत्र प्रत्ययः एव सकारः अस्ति किल ओके सन् प्रत्ययः सकारः अस्तु भगिनि अतः एव तत्र सन् प्रत्ययस्य सा इति प्रत्ययः योजनीयं भगिनी तिष्ठतु निमिषं वयम् अभ्यासकार्याणि अग्रिमं कुर्मः तदनन्तरं सकारः अपि योजितुं कथं रूपं सिद्ध्यति तदनन्तरं कुत्रचित् सकारः भवति कुत्रचित् शकारः भवति किमर्थं तत्र इडागमस्य कारणेन सर्वं वयं पश्यामः अतः चिन्ता मास्तु अस्तु इदानीं वयं किं कुर्मः केवलं तत्र परिचयः आवश्यकं रूपाणि परिचयः आवश्यकम् अतः किञ्चित् ते अभ्यासं कुर्मः इदानीम् अत्र एकवचने सन्ति सर्वे बहुवचने किं भवति इति वदन्तु चैत्रा महोदय तदनन्तरं विभूति महोदय श्रीकान्त महोदय रुक्कु महोदय तदनन्तरं मधुमति महोदय क्रमेण गच्छामः मुमुक्षति मुमुक्षन्ति मोक्तुं विग्रहवाक्यमपि वदतु मोक्तुम् इच्छन्ति सम्यक् विभूति महोदय अनम्यूट करोतु महोदय खादितुम् इच्छन्ति एतत् रूपं किं भवति चिकादिशति चिखादिशन्ति सम्यक् श्रीकान्त महोदय जिगमिषन्ति विग्रहवाक्यमपि वदतु गन्तुम् इच्छति गन्तुम् इच्छन्ति गन्तुम् इच्छन्ति
वक्तुम् इच्छन्ति विवक्षन्ति लिलिक्षन्ति सम्यक् लेखितुम् इच्छन्ति सम्यक् लिलिखिषन्ति लिलिखिषन्ति लेखितुम् इच्छन्ति रक्षिषन्ति रक्षितुम् इच्छन्ति विभूति महोदय चिकीर्षन्ति कर्तुम् इच्छन्ति सम्यक् तितीर्षन्ति तरितुम् इच्छन्ति धन्यवादः महोदय श्रीकान्त महोदय already titirshante ditsanti datum icchanti सम्यक् आप्तुम् इच्छन्ति ईप्सन्ति सम्यक् सुषुप्सन्ति स्वपितुम् इच्छन्ति I thought that was my turn. Okay. Sorry भगिनी अस्तु मुमुक्षति मुमुक्षन्ति तादृशं तस्य विग्रहवाक्यं मोक्तुम् इच्छति इच्छन्ति इति भवति तादृशमेव सर्वेषु सन्नन्ते अपि द्वित्वं भवति अतः अत्र प्रथमः अक्षरं किमर्थं तत्र चिकादिशति इत्युक्ते किमर्थं तत्र चिकारः किमर्थं गमिष्यति तत्र जिगमिष्यति तत्र जकारः एतत् सर्वम् अभ्यासकार्याणि कुर्मः चेत् अवगच्छन्ति कोऽपि वक्तुं शक्नोति वा तत्र सोपानानि सन्ति किल अभ्यासकार्याणि कोऽपि वक्तुं शक्नोति वा सोपानानि कानि इति द्वित्वं haladi something and then hrasvam haladihi sheshah ityukte reminder only that varna that retains that is the only letter that remains haladi sheshah or haladihi sheshah then hrasvam then that's the fourth letter becomes the third and then kuhoshchu kuhosh just now I remember that kuhoshchu anantaram अभ्यासे चर्चा चर्चा अभ्यासे चर्चा अत्र एकमपि सोपानं भवति सन्नन्ते प्रथमः वर्णः अकारः अस्ति चेत् तस्मिन् स्थाने इकारादेशः भवति वयम् उदाहरणं पश्यामः स्पष्टं भवति पुनः वदतु भगिनी प्रथमः वर्णः अकारः अस्ति चेत् वयं पश्यामः उदाहरणं पश्यामः आदौ तदनन्तरं स्पष्टं भवति अकारस्य स्थाने इकारादेशः भवति अत्र द्वित्वं भूत्वा खाद् इति भवति हलादिशेषः तत्र किं भवति खाद् खाद् तदनन्तरं कखाद ह्रस्वः भवति का इत्यस्य ह्रस्वः क भवति तदनन्तरं ककादः चकार च कुहोशुः इत्यर्थे
खकारस्य स्थाने छकारः भवति च छ Then छ भवति महाप्राणवर्णः छ महाप्राणः किमर्थम् अत्र द्वितीय द्वितीयः वर्णः अतः तस्मिन् स्थाने च वर्गीय द्वितीयवर्णः चकारः आदेशः भवति तदनन्तरं छकारस्य स्थाने अल्पप्राणचकारः भवति अत्र द्वितीयवर्णः अस्ति महाप्राणवर्णः अतः अल्पप्राणवर्णः प्रथमः वर्णः आदेशः भवति चकाद् इति तदनन्तरम् अत्र चकारः अकारः अन्ते अस्ति किल इच् योगः च अस्ति अतः स्थाने इ आदेशः भवति च योगः इ चि च चि इति भवति अतः एव चिकाद् चिकाद् अत्र सनन्तरूपं किं भवति वयं दृष्टवन्तः तत्र चिकादिशति इति भवति किल अत्र चिकादिशति इति अस्ति किमर्थं चिका इत्युक्ते अभ्यासकार्याणि अन्तिमसोपाने अकारस्य स्थाने इकारः भवति अतः च चि इति भवति अन्य सर्वाणि सोपानानि यथा ज्योत्यादिगणे भवति तादृशमेव तत्रापि अत्र सन्नन्ते एकमपि सोपानम् अस्ति आदौ अकारः अस्ति चेत् तस्मिन् स्थाने इकारः आदेशः भवति अतः चकाद् चिकाद् इति भवति तदनन्तरं सन्नन्तप्रत्ययः योजयित्वा चिकादिशति सन्नन्तप्रत्ययः तिङन्तं योजयित्वा चिकादिशति इति भवति कोऽपि प्रयत्नं करोति वा वेगेन कुर्मः वा किञ्चित् मधुमती महोदय भवती करोति वा आम् महोदय पट् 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 फलादिशेषः प पट् ह्रस्वः प पट् ह्रस्वः किमपि नास्ति so puhotsuhu will be pa again kimapi nasti then abhyase charcha again nothing I mean and adau a is there so it becomes pipat so then it becomes pipatishati सम्यक् चैत्रा महोदय भवती वदति वा क्षिप् क्षिप् द्वित्वं भवति क्ष स्थाने किं तिष्ठति क्षि तिष्ठति क्षि क्षिप् न किमर्थं शकारः अत्र क्ष तत्र क अस्ति तदनन्तरं शकारः अस्ति प्रथमः हल् वर्णः एव शिष्यते किल हलादिः क्ष क्षिप् न अत्र ककारः शकारः अस्ति वा क्ष तदनन्तरम् इकारः अस्ति क्षि किम् आवश्यकं ककारः एव तिष्ठति क क्षिप् कि क्षिप् इति भवति प्रथमः हल् वर्णः प्रथमः स्वरः अच् वर्णः ह्रस्व अकर्णा भवति ह्रस्व एव अस्ति पुः सूत्रेण ची इति भवति ची क्षिप् अभ्यासे चर्चा तन्न भवति नेक्स्ट वन आल्सो इट इज सेम ची क्षिपति ची क्षिपि एव भवति तत्र अकारः अस्ति चेदेव इकारः भवति तत्र इकारः एव अस्ति इति कारणेन किमपि तत्र अन्तिमसोपानस्य आवश्यकता एव नास्ति तत्र अतः ची क्षिपि एव भवति विभूति महोदय गम गम
एकनिमिषं मधुमती महोदय किमपि संशयः अस्ति वा? आं महोदय हा so it is pipatishati correct pipatishati no for pat it is पिपठिष्यति pipatishati so this will be chi ship how will this become ति क्षिपशति chi chip chipashati भगिनी वयम् अनन्तरं कुर्मः वा? आदौ वयम् एतस्मिन् विषये okay स्पष्टं अत्र किञ्चित् कार्यमपि अस्ति इडागमः इति कार्यं भवति तदनन्तरं सकारः किमर्थं शकारः भवति सर्वम् अस्ति अतः इदानीं विभूति महोदय क्षम्यतां वदतु हलादिशेषः ग गम् ह्रस्व नास्ति कुहोश्चुः अपि नास्ति किमर्थं कुहोश्चुः नास्ति का वर्गीयवर्णः एव किल ज जगम् अभ्यासे चर्च अभ्यासे चर्चा नास्ति नास्ति जकारः तृतीयः वर्णः केवलं चतुर्थः वर्णः द्वितीयः वर्णः एव महाप्राणवर्णः अतः तत्र अल्पप्राणवर्णः एव जकारः अतः ज अल्पप्राणः अस्ति देन् ज जी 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 गम् जिगम इति भवति जिगमिष्यति जिगम् अस्तु धन्यवादः मधुमती महोदय रुकु महोदय क्षम्यतां रुकु महोदय तदनन्तरं मधुमती महोदय या धातुः द्वित्वं या देन् हलादिशेषः या हलादिशेषः या एव that doesn't no कार्यं न भवति हलादिशेषः किमपि कार्यं न भवति केवलम् एकः एव हल्वर्णः अस्ति अतः हलादिशेषः न भवति ह्रस्वस्य विषये या देन् कुहोश्चुः तदपि नो कोऽपि न कार्यं भवति कुहोश्चुः अभ्यासे चर्चा अपि किमपि कार्यं न भवति नास्ति वर्गीयवर्णः नास्ति अतः संशयः मास्तु देन् आदौ to e so इयासते इति भवति I'm sorry इयासति ससि सति इत्येव चिन्तयामि इयासति इत्येव चिन्तयामि आम् ओके सर्वे परस्मैपदे what you are going to tell us न परस्मैपदी तत् अत्र या धातुः परस्मै धातुः एव अत्र अदादिगणस्य धातुः याति इति एव तत्र भवति अतः तत्रापि परस्मै धातुरूपमेव भवति अतः इयासति so अपरस्मैपदी धातुः सन्नन्त धातु अपि परस्मैपदे भवति so आत्मनेपद ओके अस्तु ओके अत्र काद् धातुः खादति धातुपाठे अस्ति किल काद् धातुः तस्य रूपं तत्र परस्मैपदी रूपमेव अतः तत्र सन्नन्ते अपि परस्मैपदी रूपमेव
तस्मिन् विषये अपि वयम् अनन्तरं पश्यामः। अस्तु, इदानीं पट् इति धातुः सेट् धातुः, तस्मिन् विषये अपि अग्रे वयं पश्यामः। इदानीं जानन्तु पट् इति धातुः सेट् इति धातुः। यथा परस्मैपदी धातुः इति अस्ति, आत्मनेपदी धातुः, सकर्मकधातुः, अकर्मकधातुः, तादृशं सेट् धातुः इति अपि अस्ति। तत्र सेट् धातुषु एव इकारस्य आगमः भवति। अतः पट् इति धातुः सेट् धातुः, अतः एव तत्र इकारस्य आगमः अस्ति। इट् आगमः, इडागमः। तदनन्तरं सन् प्रत्ययः योजनीयं, तदनन्तरं तिङ् प्रत्ययः अपि। अतः एव सकारस्य स्थाने शकारः अपि भवति। तदपि किमर्थम् इति अहम् अनन्तरं वदामि, किन्तु जानन्तु तत्र सकारस्य स्थाने शकारः भवति। अतः पिपठिष्यति, अतः पिपठिष्यति। अत्र इकारस्य आगमः अस्ति, तदनन्तरं सकारस्य स्थाने शकारः आदेशः भवति। पिपठिष्यति। तो महोदय प्रश्नः, आदौ अकारस्य इडागम भवति, तद् इस् नाट् रिलेटेड् टु इडागम। I mean, that is not related to state or anit. Okay. That's for all dhatus. Okay. इडागमः सर्वदा प्रत्ययात् पूर्वमेव भवति। Okay. इडागमः सर्वदा प्रत्ययात् पूर्वमेव भवति। अत्र काद् इति धातुः प्रत्ययः नास्ति। तस्मात् पूर्वं सि इति अस्ति चेत् इडागमः कारणेन नास्ति। सूत्रमस्ति अकारस्य स्थाने इकारादेशः भवति इति। अतः अस्तु, क्षिप् इति धातुः अनिट् धातुः। अनिट् इत्युक्ते तत्र इडागमः न भवति इति अर्थः। इडागमः न भवति, इकारस्य आगमः न भवति। तत्र सकारः सकारः एव भवति। अतः चिक्षिप्सति, चिक्षिप्सति। यदा सकारात् पूर्वम् इडागमः भवति, तदा सर्वदा सकारस्य स्थाने शकारः आदेशः भवति। सकारात् पूर्वम् इडागमः न भवति, इकारः नास्ति, अतः तत्र सकारः एव भवति। तस्य स्थाने शकारस्य आदेशः नास्ति। एतादृशमपि स्मरन्तु। सकारात् पूर्वम् इकारः अस्ति चेत्, इडागमः भवति चेत् सकारस्य स्थाने शकारः भवति। सकारात् पूर्वम् इडागमः न भवति चेत्, इकारस्य आगमः नास्ति चेत्, तत्र सकारः सकारः एव तिष्ठति। तस्य स्थाने शकारस्य आदेशः न भवति। अत्र पट् इति सेट् धातुः, अतः इकारस्य आगमः अस्ति, इडागमः भवति। क्षिप् इति अनिट् धातुः, अन्य इट्, तत्र इट् न भवति, अतः तत्र इकारस्य आगमः नास्ति। सकारात् पूर्वम् इकारः नास्ति इति कारणेन सकारः सकारः एव तिष्ठति। अतः एव चिक्षिप्सति। इदानीं वयम् इडागमः विषये पश्यामः। इडागमः इत्युक्ते किम्, एतस्मिन् विषये पश्यामः। इट् आगमः एव इडागमः। तत्र प्रत्ययस्य इट् आगमः भवति। प्रत्ययः इट् इति प्रत्ययः, तस्य आगमः भवति। इकारः आगमः, टकारः तत्र इत्। स्मरन्ति वा, वयं रुदादिगणे स्थाननिर्णयः इति विषयः पठितवन्तः। टित्, कित्, नित् इति। तत्र टित् इत्युक्ते किम्? टकारः इस् अ मार्कर्, अनुबन्धवर्णः।
अत्र इट् इति अस्ति, तस्य लोपः भवति, किन्तु ट इति अन्ते भवति चेत् किं सूचयति? कुत्र इकारस्य आगमः भवति? अत्र इट् इति अस्ति, इकारस्य आगमः, तत्र टकारः अपि अस्ति, किन्तु तस्य लोपः भवति इत् वर्णः इति कारणेन। किन्तु टकारस्य टकारः तत्र अस्ति चेत् तत्र तस्य कार्यं किम् इत्युक्ते किं सूचयति? इकारस्य आगमः कुत्र भवति? आदौ भवति वा, अन्ते भवति वा, मध्ये भवति वा इति सूचयति। अत्र इकारः इति प्रत्ययः तस्य आगमः भवति, तत्र टकारः अस्ति इति कारणेन पूर्वमेव भवति, आदौ एव भवति, प्रत्ययात् पूर्वं भवति। उदाहरणं पश्यामः, पठितुम् इति अस्ति, तत्र पट् इति धातुः, इकारस्य आगमः भवति, आगमः तुम् इति प्रत्ययात् पूर्वं भवति। सर्वदा इकारः प्रत्ययात् पूर्वमेव भवति। तत्र इट् ट इति स्थाननिर्णयः भवति। तत्र इकारस्य आगमः कुत्र भवति इति स्थानि किम् इति सूचयति। टकारः इत्युक्ते आदौ भवति, पूर्वं भवति इति अर्थः, प्रत्ययात् पूर्वं भवति। तादृशं तवतु इति प्रत्ययः, तवान् पुल्लिङ्गे अस्ति, तवत् इति तस्य प्रातिपदिकं, पठितवत् इति प्रातिपदिकं, पुल्लिङ्गे पठितवान्, तत्र किं भवति? पट् इति धातुः, तत्र तवान् इति प्रत्ययः, तवतु प्रत्ययः, तवतु रूपं, तस्मात् पूर्वमेव इकारः भवति। इत् इकारस्य आगमः सर्वदा प्रत्ययात् पूर्वमेव भवति। तदेव पठितुं, तुम् इति तुमुन् प्रत्ययः, अतः इकारस्य आगमः तस्मात् पूर्वं भवति। पठितवान्, तत्र तवान् इति तवतु प्रत्ययः, तवतु तवत्, तस्य पुल्लिङ्गरूपं तवान्, अतः इकारस्य आगमः तस्मात् पूर्वं भवति। तवान् तस्मात् पूर्वमेव भवति। पिप्पटिश, तत्र किं भवति? पिप्पट् इकारस्य आगमः भवति, कुत्र भवति? सकारात् पूर्वं भवति। So this will be the first pratyaya to get added to the dhatu. Rest of the dhatus follow it, rest of the pratyayas follow it. So ikarah eva adau bhavati, anantaram eva san pratyayah, ting pratyayah sarvam. Atah pipat iti dhatuh sannanta dhatuh, tatra ikarasya agamah bhavati, san iti pratyayah, sa iti san pratyayah tasmat purvam bhavati. Atah इकारस्य आगमः सर्वदा प्रत्ययात् पूर्वम् एव। अत्र सकारः शकारः इति भवति, अतः एव पिपटिश। महोदय वदतु महोदय। तस्य इकारस्य नाम अस्ति वा, लैक प्रत्यय और प्रत्ययस्य नाम श्रूयमाण शब्दः, इट्स् सन् प्रत्यय इति उच्यते। सो तत्र दट् ई डस् इट् हैव न, इट् जस्ट् ई प्रत्ययः इडागमः एव, तावदेव। सो इट्स् नाट् इवन् अ प्रत्यय. It is a pratyaya. It is a pratyaya. Oh, okay, okay. So it is the very first pratyaya. Okay, okay. यथा सन् प्रत्ययः तादृशं, किन्तु तस्य नाम इडागमः एव वयं वदामः। इकारस्य आगमः, अतः इडागमः। भगिनी, एतत् सकारस्य स्थाने शकार केन सूत्रेण तिष्ठति भगिनी? अनन्तरं भवति, अग्रिम स्लैड् मध्ये अस्ति। अस्तु, किन्तु इडागमः सर्वेषां प्रत्ययानां न भवति। तत्र अजादिप्रत्यये इकारः
इकारस्य आगमः न भवति। अनीयर् इति प्रत्ययः अस्ति किल, पठनीय, गमनीय, तत्र प्रत्ययः प्रथमः वर्णः अजादिः अच् आदिवर्णः भवति चेत्, किमपि स्वरः प्रत्ययस्य प्रथमः वर्णः भवति चेत् तस्मात् पूर्वम् इकारः न भवति, इकारस्य आगमः न भवति। यकारादिः यदा यकारः प्रत्ययः इति भवति, उदाहरणार्थं कर्मणि, कर्मणि प्रयोगे यकारः एव प्रत्ययः, यक्, यकारः एव तत्र प्रत्ययः। पठ्यते, गम्यते, लिख्यते, वन्द्यते, तत्र यकारः भवति प्रत्ययः। यथा तवतु तत्र तवत् भवति, तथा कर्मणि प्रयोगे यकारः भवति, यकारः एव प्रत्ययः, तत्रापि इडागमः न भवति। अतः तत्र यदा प्रत्ययस्य प्रथमः वर्णः किमपि स्वरः भवति, अजादिः अस्ति चेत् तत्र इकारस्य आगमः न भवति। तादृशं प्रत्ययः यकारः इति अस्ति चेत्, कर्मणि प्रयोगस्य प्रत्ययः यकारः, तत्रापि इकारस्य आगमः न भवति। महोदय, धातुः अपि सेट् भवति, वदामि। आदौ प्रत्ययस्य विषये जानीमः। सर्वदा इकारस्य आगमः प्रत्ययात् पूर्वं भवति एव, किन्तु तत्र अपवादः अपि अस्ति। अजादिः अच् आदिवर्णः भवति चेत् प्रत्यये तत्र इकारस्य आगमः न भवति। तादृशं यकारः प्रत्ययः अस्ति चेत् तत्रापि इकारस्य आगमः न भवति। इकारस्य आगमः कुत्र कुत्र भवति? यकारं विना अन्य हलादि प्रत्ययानाम्। आदौ वयम् अजादि विषये दृष्टवन्तः। अजादि प्रत्ययः सन्ति चेत् तत्र इकारः न भवति, इकारस्य आगमः न भवति। यदा हलादिः सन्ति चेत्, हल् वर्णः प्रत्ययात् प्रथमः वर्णः भवति चेत् तत्र यकारः प्रथमः वर्णः अस्ति चेत् तत्रापि इडागमः न भवति। अत्र पश्यन्तु, तत्र प्रथमः वर्णः, सर्वे अपि हल् वर्णः एव प्रथमः वर्णः, किन्तु यकारः नास्ति। तत्र तकारः अस्ति, तत्र सकारः अस्ति, तत्र तकारः अस्ति। अतः तत्र सर्वत्र प्रत्ययात् पूर्वम् इकारस्य आगमः भवति। किमपि संशयः अस्ति वा? किमपि संशयः अस्ति चेत् पृच्छन्तु। इडागमः उच्चारण सुलभार्थं तत्र आगच्छति तदपि सर्वे आगम और विषये everything is boiling down to when you talk, when you say, because Bhasha developed as a spoken language. So it looks as if everything happens because to make Ucharanam Sulabham. उच्चारणं प्रथमकार्यमेव, सत्यम्। अस्तु, अतः हलादि प्रत्ययाः प्रथमः वर्णः अत्र हलादि हल् वर्णः सन्ति चेत् यकारं त्यक्त्वा अन्ये वर्णाः भवति चेदेव तत्र इकारस्य आगमः भवति। इदानीम् इडागमः प्रत्ययविषये वयम् इदानीं दृष्टवन्तः। धातुविषये किं भवति? सर्वेषु धातुषु इडागमः भवति वा इत्युक्ते न। इडागमः सर्वेषु धातुषु न भवति। सेट्
अनिट् वेट् इति धातवः त्रिविधा सन्ति। सेट् इत्युक्ते स इट्, सः इडागमः तत्र भवति, सः इति अर्थः। अनिट् इत्युक्ते न भवति, इडागमः न इट्, इडागमः न भवति। वेट् इत्युक्ते वा इट्, वा इत्युक्ते विकल्पः, विकल्पेन भवति, तत्र इडागमः विकल्पेन भवति। सेट् इट् योग्य प्रत्यये परे नित्यम् इडागमः भवति। अत्र सर्वेषु सेट् धातुषु इडागमः भवति, प्रोवैडेड् द प्रत्यय आल्सो क्वालिफैस्। अतः इडागमः इत्युक्ते तत्र विषयद्वयमस्ति, प्रत्ययः अपि इडागमः तत्र भवितुम् अर्हति वा, प्रत्ययस्य विषये अपि द्रष्टव्यं, तदनन्तरं धातुविषये अपि द्रष्टव्यं। सेट् धातुः वा नो चेत् वेट् धातुः वा, तत्र एव इडागमः भवति। अत्र पट् खाद् क्रीड् ये सर्वे अपि सेट् धातवः। अत्र तवतु रूपे क्त तव्यत् तुमुन् त्वा एतेषु सर्वेषु प्रत्ययेषु अपि इकारस्य आगमः भवति। अतः एव तत्र धातुः अपि सेट् धातुः एव, पट् खाद् क्रीड्। अतः द्वयमपि तत्र साध्यं, तत्र धातुविषये अपि इडागमः भवति एव, प्रत्ययस्य विषये अपि इडागमः भवति एव। अतः तत्र इकारस्य आगमः अस्ति। पठितवत्, पठित, पठितव्य, पठितुं, पठित्वा, अत्र सर्वत्र इकारः श्रूयते। तादृशमेव खाद् धातौ अपि, खादितवत्, खादित, खादितव्य, खादितुं, खादित्वा, ये सर्वेषु अपि, क्षम्यतां, ये सर्वेषु अपि सर्वे प्रत्ययाः तकाराद सकारादि प्रत्ययाः, इट लुक्स लाइक सर्वे प्रत्ययाः, these all they all start with the takara eva. तत्र का अस्ति किल, तत्रापि का भवति, इक्त्वा, इट्स् नाट् त्वा, इट् इस् इक्त्वा। तत्र तवतु अपि अस्ति, ता अपि अस्ति, क्त्वा, तत्रापि इक् भवति। अतः तत्र पश्यन्तु, तत्र तवतु ता तव्यत् तुमुन् त्वा एषु सर्वेषु अपि इकारस्य आगमः भवति। अनिट् इट् योग्ये प्रत्यये परेपि इडागमः न भवति। Even though the pratyaya qualifies, तदापि तत्र अनिट् धातुः इति कारणेन इडागमः न भवति, इकारस्य आगमः न भवति। उदाहरणार्थं न्या धातुः, त्यज्, दृश्, ये सर्वे अनिट् धातुः। अतः एव ज्ञातवत्, ज्ञात, ज्ञातव्य, ज्ञातुं, ज्ञात्वा, इकारस्य आगमः तत्र नास्ति। त्यज्, त्यक्तवत्, त्यक्त, त्यक्तव्य, त्यक्तुं, त्यक्त्वा, तत्र त्यक्त्वा भवति, दोषः अस्ति। एकनिमिषं परिष्करोमि, एकनिमिषं। त्यक्त्वा, अतः तत्र पश्यन्तु, क्षिप् इति धातुः अस्ति, तदपि अनिट् धातुः, तत्रापि इडागमः न भवति। अतः प्रत्ययः अपि इडागमस्य विषये तत्रापि भवितुम् अर्हति वा, प्रत्ययः, धातुः अपि सेट् धातुः अस्ति चेदेव इकारस्य आगमः भवति, अनिट् धातुषु न भवति। किमपि संशयः अस्ति वा? वेट् धातोः विषये विकल्पेन भवति, रूपद्वयं भवति, रूपद्वयं भवति। तत्र इडागमः अपि
अस्ति तत्र इडागमः नास्ति चेदपि तत्र अन्यत् रूपम् अस्ति। इडागमः तत्र विकल्पेन भवति। तृप् गुप् नश् ये सर्वे वेट् धातवः। धातुपाठे गत्वा दृष्ट्वा एव। किन्तु प्रतीकधातवः वयं ज्ञातुं शक्नुमः, तस्मिन् विषये अपि अस्ति अग्रिम स्लैड् मध्ये। अस्तु, वयम् आदौ एतस्मिन् विषये पश्यामः। तत्र वेट् धातुः रूपद्वयं भवति। किमर्थं चेत् इकारस्य आगमः अस्ति चेत् रूपम् एकं रूपम्, इकारस्य आगमः नास्ति चेत् अन्यत् रूपम्। एतादृशं ये सर्वेषु प्रत्ययेषु कृदन्त प्रत्ययेषु भवति। अस्तु, अहं केवलम् एकमेव उदाहरणं स्वीकृतवती, किन्तु अत्र गत्वा पश्यन्तु। तृप् इति धातुः अस्ति चेत् तस्य रूपं कथं भवति, गुप् इति नश् इति धातुः अस्ति चेत् तस्य रूपं किं भवति इति पश्यन्तु अनन्तरम्। अस्तु, अत्र सन्नन्ते वयं दृष्टवन्तः, कुत्रचित् सकारः इति भवति, कुत्रचित् शकारः इति भवति। कुत्र सकारः कुत्र शकारः? यदा प्रत्ययः सकरात् पूर्वं, सन् प्रत्ययः सकारः, तस्मात् पूर्वम् एतेषु किमपि वर्णः अस्ति चेत् तत्र मूर्धन्य शकारादेशः भवति। इन् कु। इन् इत्युक्ते किम्? केवलम् अकारः आकारः त्यक्त्वा अन्ये वर्णाः। अत्र पश्यतु, इन् प्रत्याहारः इत्युक्ते, अत्र इन् प्रत्याहारः इत्युक्ते इकारः अस्ति, इन् इन् इत्युक्ते एतद् नास्ति, द्वितीय इन्, तथैव इन् प्रत्याहारः तत्र इ उ ऋ ल ए ओ ऐ औ ह य व र ल, ये सर्वे वर्णाः किमपि एकः वर्णः तत्र सकारात् पूर्वं भवति चेत् तत्र शकारादेशः भवति। इन् प्रत्याहारः अस्ति चेत् तत्र शकारादेशः भवति। इन् इत्युक्ते केवलम् अकारः त्यक्त्वा अन्ये सर्वे स्वराः। अकारः इत्युक्ते तत्र ह्रस्व अकारः दीर्घ अकारः द्वयमपि, अतः ह्रस्व अकारः दीर्घ अकारः त्यक्त्वा अन्ये स्वराः, तदनन्तरं हकारः यकारः वकारः रेपः लकारः, एतेषु किमपि वर्णः सकारात् पूर्वम् अस्ति चेत् तत्र शकारादेशः भवति। महोदय, सर्वदा इन् प्रत्याहार इत्युक्ते प्रथम णकारः सूत्रे भवति, किमपि वार्तिकायां सूचयति। तत्र नकारः इत्युक्ते प्रथमः नकारः वा नो चेत् द्वितीयः वा तत्र सूचयति, किन्तु एतस्मिन् विषये इन् इत्युक्ते द्वितीयः नकारः एव। अतः अकार आकार त्यक्त्वा अन्ये स्वराः, तदनन्तरं हकार यकार वकार रेपः लकाराः, एतेषु किमपि एकः वर्णः सकारात् पूर्वं भवति चेत् तत्र शकारादेशः भवति। तदनन्तरं तत्र एकमपि विषयः अस्ति, इन् प्रत्याहारः, तदनन्तरं
क्षम्यताम्, एकनिमिषम्। तत्र पश्यन्तु, केवलम् इन् प्रत्याहारः नास्ति, तदनन्तरं कु इति अपि अस्ति। कु इत्युक्ते का वर्गीयवर्णाः सर्वे, क ख ग ग ङ। एतेषु किमपि वर्णः अपि सकारात् पूर्वं भवति चेत् तत्रापि शकारादेशः भवति। अन्ये व्यञ्जनानि भवति चेत् न भवति शकारादेशः। किन्तु स्मरन्तु, तत्र इन् प्रत्याहारे हकारः अस्ति, ह य व र ल अस्ति, पञ्चवर्णाः व्यञ्जनानि, पञ्चव्यञ्जनानि सन्ति तत्र। किन्तु वर्गीयवर्णेषु तत्र केवलं कवर्गीयवर्णाः सन्ति चेत् तत्र शकारादेशः भवति। अतः वदतु। उदाहरणं दर्शितुं पश्यामः, वयं पश्यामः। आगच्छति। एकनिमिषम्। अतः आदौ स्मरन्तु, इन् प्रत्याहारः, तदनन्तरं कु, कावर्गीयवर्णाः ते एव सन्ति चेत्, तेषु किमपि एकः वर्णः अस्ति चेत् तत्र शकारादेशः भवति। सकारादेशः would it be considered as a sandhi? आम्, षत्वम्। Okay. Shatvam. Okay. Just like यथा नत्वं, this is also okay. षत्वम्। इन् प्रत्याहारे अकारः आकारः एतौ विहाय सर्वे स्वराः, तदनन्तरम् अन्तस्थाः इत्युक्ते तत्र ह य व र ल ते वर्णाः, ये सर्वे अपि समाविश्यन्ते तत्र सन्ति। एवमेव कु इत्यनेन सर्वेषां कावर्गीयवर्णानां ग्रहणमपि तत्र भवति। अत्र इन् कु इति स्मरन्तु। इन् प्रत्याहारः, कु इत्युक्ते कावर्गीयवर्णाः। अत्र वाक् इति शब्दः, तस्य सप्तमी बहुवचनं किं भवति? वाक् योगः सुप्रत्ययः, विभक्तिरूपाणि। वाक् इति शब्दः, तत्र वाक्षु इति भवति। अत्र किमर्थं सु शु इति भवति चेत् तत्र कावर्गीयवर्णः ककारः अस्ति सकारात् पूर्वम्, अतः एव वाक्षु। तादृशमेव बहवः हलन्तवर्णाः सन्ति किल, गुणीषु, तदनन्तरं हरिषु। किमर्थं तत्र लतासु इति अस्ति सप्तमी बहुवचनं, तत्र आकारः अस्ति सकारात् पूर्वम्, अतः एव तत्र लतासु, रमासु। तादृशं भवत् शब्द, तत्रापि भवत्सु। किमर्थं भवत्सु इति अस्ति? सकारात् पूर्वं तकारः अस्ति, का नास्ति तत्र, तकारः अस्ति, अतः एव भवत्सु। किन्तु भवतीषु, स्त्रीलिङ्गे भवतीषु ईकारः भवति। अतः गच्छन्तु, तत्र भाषाप्रवेशः पुस्तकम् अस्ति चेत् तत्र गत्वा पश्यन्तु, रूपाणि सन्ति किल अन्तिमपुटे, तत्र गत्वा पश्यन्तु किमर्थं मरुत्सु इति अस्ति, किमर्थं भवत्सु, किमर्थं गुणीषु, लतासु, रमासु, सर्वं पश्यन्तु। अतः तत्रापि पिपट् इ स ति, सकारात् पूर्वम् इकारः अस्ति। केवलम् अकारः आकारः अस्ति चेदेव सकारः एव तिष्ठति। सकारात् पूर्वं किमपि अन्ये स्वराः, अकार आकारः त्यक्त्वा किमपि अन्ये स्वराः भवति चेत् तत्र शकारादेशः भवति। अतः
पिपठिष्यति, अतः एव पिपठिष्यति। आदौ पट् इति धातुः इडागमः सेट् धातुः, अतः इकारस्य आगमः भवति। सर्वदा इकारस्य आगमः प्रत्ययात् पूर्वमेव भवति। तत्रापि सकारः इति सन् प्रत्ययः, तस्मात् पूर्वम् इकारः अस्ति। इनुको इति सूत्रेण इति एकं सूत्रमस्ति तत्र, अतः एव तत्र इकारः अस्ति इति कारणेन सकारस्य स्थाने षकारादेशः भवति, अतः एव पिपठिष्यति। महोदय, इन्तु इति सूत्रं applicable सर्वत्र, I mean other than सर्वत्र, आम् सर्वत्र, यत्र यत्र सकारः अस्ति तत्र सर्वत्र, तस्मात् पूर्वं। धन्यवादः महोदय। किमपि संशयः अस्ति वा? वयम् उदाहरणं पश्यामः, तस्मिन् समये स्पष्टं भवति। अतः वयं किम् इदानीं कुर्मः, अनिट् धातवः सर्वे आकारान्त धातवः अनिट् धातवः, आकारान्त धातवः सर्वे अपि अनिट् धातवः, अतः तत्र सर्वत्र सकारः एव भवति। आकारान्त धातुः अस्ति चेत् तत्र सर्वत्र सकारः एव भवति। अतः पा इति धातुः अनिट् धातुः, तदनन्तरं पिपा इति तस्य रूपं सनन्तरूपं भवति। पा इति अनिट् धातुः, धातुपाठे यत् धातुः अस्ति तत्र एव तद् सेट् वा अनिट् वा तद् सर्वं वयं ज्ञातुं शक्नुमः। पा इति धातुः अनिट् धातुः, अतः तत्र किं भवति, तत्र इडागमः न भवति, केवलं सन् प्रत्ययः तत्र योजनीयं, तिङ् प्रत्ययः योजनीयम्, अतः एव पिपासति। सकारः षकारः इति न भवति, तत्र सकारात् पूर्वं किम् अस्ति, आकारः एव अस्ति, अतः तत्र पिपासति। तादृशमेव सर्वेषु आकारान्त धातुषु केवलं सा एव भवति, षकारः न दृश्यते। अत्र अहं धातुपाठे यः धातुः अस्ति तदेव अहम् अत्र दर्शयामि। किमर्थं चेत् ये सर्वे अपि अनिट् धातवः, आकारान्त धातवः सर्वे अपि अनिट् धातवः, तेषां लट् रूपं सामान्य लट् रूपं ग्रासति, किन्तु सन्नन्तरूपं जिग्रासति। जिग्रास एव तस्य सन्नन्त धातुः। ति त्यजतु, ति त्यक्त्वा किम् अवशिष्यते, तदेव सन्नन्त धातुः। जिग्रास, चिक्यास, पिपास, बिभास, इयास, विवास, दिद्मास, जिहास, ये सर्वे सन्नन्त धातुः। तत्र केवलं तिङ् प्रत्ययः योजनीयः। यथा आकारान्त धातवः सर्वे अपि अनिट् धातवः, अत्र विशेषरूपाणि अपि सन्ति। दा धातुः दित्सति इति भवति, सन्नन्तरूपं दित्सति। सन्नन्त धातुः किम्? निच् एण्ड् सा। दित्स। सन्नन्त धातुः किं भवति? दित् अण्ड् दित्स, दित्स एव सन्नन्त धातुः। तत्र धित्स, दित्स, अनन्तरं मित्स, मित्स, Shtasa. Oh, it's okay. Shnasa. So Shna and Shta is the original Aupadeshika Dhatoho Rupa. No. Tatra विशेष धातुः अतः एव अहं
अतः एव तत्र अहं स्थापितवती ये सर्वे सामान्यदातवः किन्तु तत्र किमपि विशिष्टकार्यं भवति ये सर्वे अपि विशिष्टदातवः अतः केवलं जानन्तु तत्रापि केवलं दा धातु जानन्तु ता धातु स्ना धातु अपि आम् वदतु महोदय stha has become shtha, so sa has become sha, right? So that I mean it is not one of those न धात्वादेशः नास्ति तत्र धात्वादेशः नास्ति अत्र सामान्य लट्लकाररूपे सा स्थाने तिष्ठ इति धात्वादेशः भवति किन्तु तत्र धात्वादेशः नास्ति किमपि अन्यत् कार्यं भवति भवतः ज्ञातुम् इच्छन्ति चेत् अत्र गच्छतु अष्टाधायी गच्छतु गत्वा तत्र किं भवति इति पश्यन्तु त्रस्ता इति धातुः तत्र तस्य सन्नन्तरूपं कर्तरि तिष्ठासति इति अस्ति तिष्ठास इत्यस्य न भवति इति चिन्तयामि तिष्ठासति अत्र किमपि अन्यत् कार्यमपि भवति अतः एव तत्र ति स्थाने स्था स्थाने ष्टा अत्र अतः धात्वादेशः नास्ति किमपि अन्यत् सूत्रम् अन्यत् कार्यम् अतः एव अतः विशेषधातुः इति जानन्तु तावदेव ये सर्वे सामान्यधातवः सामान्यरूपाणि सामान्यकार्याणि एव तत्र भवन्ति किन्तु तत्र किमपि अन्यत् कार्यम् अन्यत् सूत्रं सर्वं भवति एव सर्वाणि तत्र भवन्ति एव exceptions are almost equal to the ones that follow the rules. अत्र दा धातु तत्र द्वित्वं भवति किन्तु किञ्चित् अन्यत् कार्यमपि भवति अतः एव दित्सति इति अस्ति तादृशमेव अन्ये अपि तादृशमेव अतः एतेषु विषये वयं केवलं स्मर्तव्यं दा धातुः इत्युक्ते दित्सति धा धातुः इत्युक्ते धित्सति तादृशम् अनन्तरं यजन्तदातवः अपि अनिट् धातवः एव किमर्थम् इत्युक्ते एजन्तदातवः सर्वे अनिट् तत्र द्यै इति एव धातुः किन्तु तस्मिन् स्थाने आकारादेशः भवति यै स्थाने ऐ स्थाने आ इति आकारादेशः भवति अतः सर्वेषु एजन्तधातुषु आकारादेशः भवति अतः एव द्यै ध्या इति भवति गै गा त्रै त्रा वे वा शो श ये सर्वे अपि आकारान्तदातवः एव आकारादेशः भवति इति कारणेन सर्वे अपि यजन्तदातवः आकारान्तः इति भवति तदनन्तरं रूपं सामान्यतया भवति अभ्यासकार्याणि तदनन्तरं सनन्तप्रत्ययः तिङ्प्रत्ययः योजनीयं तत्रापि सकारः षकारः इति न भवति महोदय संशयः अस्ति वा मधुमती महोदय Mhodaya, Ajanta means Ajanta includes Hrasva and Dirgha. Similarly, Ajanta will include I, is it? Ajanta, A, I, O, O. Oh, all of that. Okay. A, I, O, O. अतः माहेश्वरसूत्राणि तत्र ए इत्युक्ते ये चत्वारः वर्णाः अस्ति इत्युक्ते सर्वे okay ए ऐ ओ औ ये ओंग ऐ औच
That's what the Maheshwara Sutrani says. Satyam. Evong, I, ouch. अतः ऐच् इत्युक्ते एच् इत्युक्ते एजन्तवर्णाः इत्युक्ते एवो ऐ औ। सर्वे अपि माहेश्वरसूत्राणि जानन्ति चेत् वरम्। महोदय, so तत्र for ejanta dhatavah the prathama sopanam I mean you do the dvitum after the change dhata. Okay. After the change ध्यै इति भवति, तस्य द्वित्वमेव भवति तत्र। ध्यै इति मा कुर्वन्तु। एजन्तधातुषु ध्यै आदौ ध्या इति भवति, तदनन्तरमेव कार्याणि, अभ्यासकार्याणि। So if it ends with O also, we will make it A, is it? आम्। अत्र शो इति अस्ति किल, शो शा। अतः एजन्तदातवः अपि अनिट् दातवः एव, आकारान्तदातवः अपि अनिट् दातवः, अत्र इडागमः न भवति। शिशासति इत्युक्ते कः अर्थः? शो इत्युक्ते टु कट्। अत्र स्मरन्ति वा दिवादिगणे चत्वारः दातवः, ओकारस्य लोपः तत्र भवति। शो चो so much to remember, Mahodaya. अस्तु, किमपि संशयः अस्ति वा? तित्रासते। अस्तु, तदनन्तरं सन्नन्तानां पदनिर्णयः, परस्मैपदिनः वा आत्मनेपदिनः वा। तत्र धातुपाठे परस्मैपदी इति अस्ति चेत् पूर्ववत् सनः इति सूत्रं, पूर्वं धातोः यत् पदं तदेव पदं भवति। मूलधातोः पिपठिषति इत्युक्ते तस्य मूलधातुः पट् एव, अभ्यासकार्याणि कृत्वा एव पिपठिष इति भवति, सन्नन्तं योजयित्वा। अतः मूलधातुः इत्युक्ते पिपठिषति, तस्य मूलधातुः पट्। पट् धातुः परस्मैपदी इति अस्ति चेत् पिपठिष अपि परस्मैधातुः। पूर्वं धातोः परस्मैपदं चेत् सन्नन्ते अपि परस्मैपदमेव भवति। पठति, पिपठिषति, गच्छति, जिगमिषति। पूर्वं धातोः आत्मनेपदं चेत् सन्नन्ते अपि आत्मनेपदमेव भवति। वन्दते, विवन्दिष्यते, कम्पते, चिकम्पिषते। अतः मूलधातुः परस्मैपदी वा नो चेत् आत्मनेपदी वा इति दृष्ट्वा एव वयं सन्नन्तधातुः किम् इति वयं वक्तुं शक्नुमः। अतः मूलधातुः परस्मैपदी चेत् सन्नन्त अपि परस्मैपदी, मूलधातुः आत्मनेपदी चेत् सन्नन्ते अपि आत्मनेपदी। किन्तु तत्र अपवादः अपि सन्ति, अपवादाः। एकः एव अपवादः, क्षम्यतां समयः नास्ति, अतः केवलम् अत्रैव स्थगयामः। अत्र न्या इति धातुः वस्तुतः परस्मैपदी धातुः, किन्तु सन्नन्ते जिज्ञासते आत्मनेपदी रूपं भवति। तादृशं शृणोति, श्रु धातुः, श्रु धातुः तत्र परस्मैपदी धातुः, किन्तु सन्नन्ते शुश्रूषते। दृश् धातुः तदपि मूलधातुः परस्मैपदी धातुः, दृश् धातुः परस्मैपदी धातुः,
किन्तु सन्नन्ते आत्मनेपदीरूपं भवति दिदृक्षते। अतः त्रयः धातवः यद्यपि तस्य मूलधातुः परस्मैपदी भवति किन्तु तत्र सन्नन्ते आत्मनेपदीरूपम् एव तेषां रूपाणि अस्तु। अतः त्रयः एव ञा धातुः श्रू धातुः दृश् जिज्ञासते शुश्रूषते दिदृक्षते एतादृशम्। अत्र एव वयं स्थगयामः। किमपि संशयः अस्ति चेत् पृच्छन्तु। किमपि संशयः अस्ति वा? अस्तु, किमपि संशयः अस्ति चेत् पृच्छन्तु, नो चेत् प्रार्थनाश्लोकं वयम् उक्त्वा समापयामः। प्रार्थनाश्लोकं वदति वा कोऽपि? अस्तु भगिनि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। श्रीगुरुभ्यो नमः। हरि ओम्। धन्यवादः भगिनि। धन्यवादः। शुभरात्रि। शुभरात्रि। धन्यवादः महोदय। शुभदिनं। शुभदिनं। धन्यवादः। अतिशयेन सुन्दरं स्वाभाविकं च भाष्यसे। किं रहस्यम्? अहं न शक्नोमि। न महोदय, अहमपि आदौ न वक्तुं शक्तवती। मम अपि अत्र वर्गे अहं सम्भाषणं कृत्वा एव इदानीं किञ्चित् अहं वदामि। नो चेत् पूर्वम् अहमपि किं वदामि, शब्दपरिचयः आवश्यकं किल। तत्र अहं विस्मृतवती एकः विषयः। चन्दामामा कथा पठन्तु, बहु सम्यक् सन्ति। अत्र इंटरनेट अहम् अनन्तरम् अहं शेर् करोमि। एकनिमिषम् अहं दर्शयामि। अत्र अस्तु, चिन्ता मास्तु, एकनिमिषम् अहं दर्शयामि इदानीं कुत्र अस्ति इति। अत्र गूगल क्रोम गच्छतु, तत्र गत्वा टाइप कुर्वन्तु चन्दामामा संस्कृत स्टोरी इति। संस्कृत स्टोरी अत्र चन्दामामा अत्र इंटरनेट आर्कैव इति अस्ति किल। इंटरनेट आर्कैव तत्र गच्छतु। अहं शेर् करोमि लिंक अनन्तरम् अहं सिग्नल ऐप मध्ये शेर् करोमि। तत्र पश्यतु 1984 बहवः सन्ति तत्र कथा, बहु सम्यक् अस्ति। अत्र अत्र 1 पेज स्टोरी इति अपि अस्ति। यूट्यूब मध्ये अहं दृष्टवती। यूट्यूब मध्ये गच्छतु, तत्रापि
टैप् कुर्वन्तु one page Sanskrit story iti. One Okay. page Sanskrit story. One page one page Sanskrit story Chanda Mama iti type कुर्वन्तु. तत्र एषः पुरुषः बहु सम्यक् वदति. सः बहु सम्यक् वदति. तत्र सः स्टोरी किं तस्य अर्थः कः इति आङ्ग्लभाषायां वदति. किन्तु तत्र शब्दपरिचयः बहु सम्यक् भवति. पदस्य परिचयः केवलं 10 निमिषः एव 12 निमिषः एव भवति वीडियो सर्वमपि. अत्र one page स्टोरी संस्कृत स्टोरी सः पठति. तदनन्तरं तस्य अर्थः किम् इत्यपि आङ्ग्लभाषायां वदति. अतः शृणोतु. अहं प्रतिदिनं शृणोमि. अभ्यासं कृत्वा अभ्यासं कृत्वा तत्र चन्दामामायाः इत्यपि एकः उत्तमः विषयः अस्ति. अत्र the last but one page तत्र अर्थाः सन्ति. पदपरिचयः अपि तत्र भवति. तदनन्तरं किमपि सम्भाषणं लघु सम्भाषणमपि अस्ति. तत्र केवलं शिष्टाचारः अस्ति. किन्तु तत्र लास्ट् बट् one page तत्र सम्भाषणं. तदनन्तरं कठिनशब्दानां सान्दर्भिकः अर्थः द्वयमपि बहु सम्यक् अस्ति. लघु लघु सम्भाषणं सर्वेषु पुस्तकेषु सन्ति. लास्ट् बट् one page तत्र एव भवति. I love the Mickey Mouse part. तत्र मित्रसम्भाषणं तादृशं लघु लघु सम्भाषणमपि तत्र अस्ति. पठन्तु बहु सम्यक् अस्ति. सम्भाषणमपि धन्यवादः महोदय. धन्यवादः महोदय. अहं शेर् करोमि सिग्नल् मध्ये यूट्यूब् लिङ्क् अपि शेर् करोमि. तदनन्तरं चन्दामामा लिङ्क् अपि शेर् करोमि. अत्र डाक्युमेण्ट् मध्ये अपि अस्ति इति चिन्तयामि. संस्कृत व्याकरणं डाक्युमेण्ट् अस्ति किल. अस्माकं डाक्युमेण्ट् संस्कृतव्याकरणम् इति डाक्युमेण्ट् अस्ति किल. अवर् क्लास् डाक्युमेण्ट्. अस्तु. संस्कृतव्याकरणम् इति तत्रापि सन्ति. चन्दामामा भवत्याः पेज् तद् न. तत्र एक्स्टर्नल् रिसोर्सस् इति अस्ति संस्कृतव्याकरण डाक्युमेण्ट् मध्ये. तत्र अस्ति एक्स्टर्नल् रिसोर्सस्. तत्र गत्वा पश्यतु. recommended text books अस्ति. तदनन्तरं बुक् स्टोर् इन्फो संस्कृत रिसोर्सस् इति अस्ति किल. So click here for the various list of Sanskrit resources इति अपि अस्ति तत्र. तत्र अस्ति चन्दामामा स्टोरी अपि तत्र अस्ति. यूट्यूब् लिस्ट् किमपि अन्यत् अपि यूट्यूब् लिस्ट् अस्ति. भगवद्गीता संस्कृत कोश संस्कृत अभ्यास. एकनिमिषम्. What I need is 24 more hours per day. संस्कृत स्टोरीस्. अत्र संस्कृत स्टोरीस् इति अपि अस्ति. तत्र चन्दामामा आर्कैव् तदपि अस्ति. Then interactive website.
तत्र यूट्यूब् मध्ये संस्कृत स्टोरीस् सर्वम् अस्ति, तत् पश्यन्तु। तावदेव तत्र एव अस्ति, यूट्यूब् लिङ्क् एव अस्ति तत्र, किन्तु अहं चन्दा मम लिङ्क् अपि शेर् करोमि। तत्र केवलं यूट्यूब् एव अस्ति। आं महोदय, संस्कृत स्टोरीस्, मेड्रास् संस्कृत कालेज् स्टोरीस् अपि अस्ति, तदपि सम्यक् अस्ति। तावदेव। अस्तु, धन्यवादः। धन्यवादः। शुभरात्रि, शुभदिनं। शुभरात्रि। शुभरात्रि।